ओम श्री परमात्मने नमः। गीताभ्यासे 11-15 पश्यामि देवांस्तव देवदेहे। अर्जुन उवाच। पदच्छेदैः अर्जुनः उवाच। पश्यामि देवांस्तव देवदेहे। पदच्छेदैः पश्यामि देवान् तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान्। पदच्छेदैः सर्वान् तथा भूतविशेषसङ्घान्। ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान्. Here Kamalasanastha, here the line ends, the padaha ends. But because Kamalasanatham Rushim, that has become Mru, so I have put it by a dash and then I do the Padachhedaha of the complete line. Brahmanam Isham Kamala Asanastham Rushin Cha Sarvan Uragan Cha Divyan. 11-15 वाक्यांशशः विश्लेषणम्. उद्देश्य विभागे कर्तृपदीयाः, विधेय विभागे कर्मपदीयाः अन्ये सुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः. अर्जुनः उवाच. देव सर्वान् देवान् तथा भूतविशेषसङ्घान् ईशं कमलासनस्थं ब्रह्माणं ऋषींच सर्वान् दिव्यान् उरगांच तव देहे पश्यामि. The avyayani tatha cha are associated with the karmapadiya phrases and hence are placed as shown, though with the asterisk mark. Actually, see this tatha, it is an avyaya, it should go here. Like that, this cha, avyaya, it should go here. But then, from the phraseology point of view, sarvan devan tatha bhutesh vishesh sanghan. So, they are better connected here. So, that's why I have put them with karmapadiyaha, but with asterisk mark. अव्ययशः शब्दाभ्यासः. अर्जुनः उवाच. अर्जुनः पुल्लिंगं प्रथमा एकवचनम्. उवाच वच धातोः लिटि प्रथमपुरुषः एकवचनं. वच वचं परिभाषणे टू स्पीक, टू टेल, टू टॉक अदादिः द्वितीयगणीयः परस्मैपदी द्विकर्मकः अनिट्. देव तव देहे सर्वान् देवान् तथा भूतविशेषसङ्घान् ईशं कमलासनस्थं ब्रह्माणं ऋषींच सर्वान् दिव्यान् उरगांच पश्यामि. देव विशेषणम्. अत्र पुल्लिंगं संबोधनम् एकवचनं. तव युष्मत् सर्वनाम षष्ठी एकवचनं. देहे देह पुल्लिंगं सप्तमी एकवचनं. सर्वान् सर्व सर्वनाम. अत्र पुल्लिंगं द्वितीया बहुवचनं. देवान् विशेषणम्. अत्र देव इति विशेषणम् as shown here. अत्र पुल्लिंगं द्वितीया बहुवचनं. तथा as also अव्ययम्. भूतविशेषसङ्घान् भूतविशेषसङ्घ पुल्लिंगं द्वितीया बहुवचनं. भूतेषु विशेषाः भूतविशेषाः सप्तमी तत्पुरुषः. भूतविशेषाणां सङ्घाः भूतविशेषसङ्घाः षष्ठी तत्पुरुषः. ईशम् ईश विशेषणम्. अत्र पुल्लिंगं द्वितीया एकवचनं. कमलासनस्थं कमलासनस्थ विशेषणम्. अत्र पुल्लिंगं द्वितीया एकवचनं. कमलम् एव आसनं कमलासनं कर्मधारयः. कमलासने स्थितः कमलासनस्थः उपपत् तत्पुरुषः. ब्रह्माणं ब्रह्मन् पुल्लिंगं द्वितीया एकवचनं. ऋषीन् ऋषि सेज पुल्लिंगं द्वितीया बहुवचनं. एक्चुअली पुल्लिंगं द्वितीया बहुवचनं of ऋषि is ऋषिः. ऋषिः ऋषि ऋषयः ऋषिं ऋषि ऋषिः. ऋषीन् is आर्षरूपं. च अव्ययं. दिव्यान् दिव्य विशेषणम्. अत्र पुल्लिंगं द्वितीया बहुवचनं. उरगान् उरग विशेषणम्. अत्र पुल्लिंगं द्वितीया बहुवचनं. उरसा गच्छति इति उरगः. उरसा उरस् तृतीया एकवचनं. उरस् adjective best excellent, rather neuter uraha the breast, chest, bosom. Urasikru to clasp to the bosom.
पश्यामि दृश् धातोः लटि उत्तमपुरुषः एकवचनं दृश् दृशिर् प्रेक्षणे टू सी टू लुक भादिः प्रथमगणीयः परस्मैपदी सकर्मकः अनिट् ओवरऑल मीनिंग अर्जुनः उवाच अर्जुन सेड देव तव देहे सर्वान् देवान् तथा भूतविशेषसङ्घान् ईशं कमलासनस्थं ब्रह्माणं ऋषींच सर्वान् दिव्यान् उरगांच पश्यामि. Dev, O God, in your body, tava dehe, I behold all gods, sarvan devan, and also hosts of different kinds of beings, bhuta vishesha sanghan. Actually, different kinds of special beings, vishesh. The Lord Brahma, seated on the lotus seat, Kamalasanastam, and all the seers and Rushim, and all the glowing serpents, Sarvan Divyan Uragan Chapashami. This English translation is by Dr. S. Shankar Narayanan. I have taken it from geetasupersite.iitk.ac.in. Chando Vishleshanam. Pashyami Devans Tabadeva Dehe. Ekadashaksharani. द्वे द्वे एका द्वे द्वे एका एका द्वे एका द्वे द्वे इति मात्राः द्वे द्वे एका त द्वे द्वे एका त एका द्वे एका ज द्वे द्वे ग ग त त ज ग ग गणैः इन्द्रवज्रावृत्तं सर्वांस्तथा भूतविशेषसङ्घान् एकादशाक्षराणि. हियर ऑल्सो द्वे द्वे एका द्वे द्वे एका एका द्वे एका द्वे द्वे मात्राः तत ज ग ग गणैः इन्द्रवज्रावृत्तं ब्रह्माणमीशं कमलासनस्थम् एकादशाक्षराणि. हियर ऑल्सो तत ज ग ग गणैः इन्द्रवज्रावृत्तं ऋषींश्च सर्वानुरगांश्च दिव्यान् एकादशाक्षराणि. ऋषींश्च एका द्वे एका, नॉट द्वे द्वे एका. देन द्वे द्वे एका द्वे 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 मात्राः. सो जत ज ग ग गणैः Upendra Vajravrittam. And because it is a combination of Indra Vajravrittam in the first three lines and Upendra Vajravrittam in the last line, so this Chandaha Asmin Ekadashadhyaye Panchadashe Shloke Upajati Chandaha. Swadhyaya, notes of self-study. One can see that Vishwarupa Darshanam started auspiciously, citing Brahma, the progenitor of all creation, gods, sages, celestial serpents, and hordes of other special beings. Maybe the demigods such as Yakshaha, Gandharvaha, Kinnaraha. It is also to be noted that Deva Tava Dehe. The screen was the body of Sri Krishna Bhagavan only. Rather, screen, the monitor, or the monitor, who is monitoring all this? Rather, the monitor, the keyboard, the mouse, CPU, the memory chips, the camera, sound, the intelligence, the articulation, everything, all software and hardware, everything was Sri Krishna Bhagavan himself. The thought of memory, which is an essential part of a computer, brings to mind bahuni me vyatitani janmani tavacharjuna tanyaham veda sarvani natvam vedha parantapa. Memory of Sri Krishna Bhagavan. The blessed Lord said, O Arjuna, many words of mine have passed, as well as thine. I know them all, but thou knowest not. O Parantapa, scorcher of foes. Can anyone ever think of matching that memory, which will never go corrupt? Shubhamastu.